ओ श्री मीं क्ली ग्लौ गंग गणपत नम वरवरदर्वजनमे श्रीम स्वाहा ओम ऐं श्रीमात्रे नम शिवशक्त रूप्य ओं नम शिवाय ओं वो ओं श्रीगुरुभ्यो नमगिचल वेणुगोपालदत्तात्रेय नम ओं गंग गणपत नम ओ गणपत नम गणेश्वर स्तुति कोटि दिखरकोटिव जलं बलं जितदनुज रत प्रिय उरदम सुशंक नम जघम विबुद गणेशर शुचिव्रत दिनकोटिव्रहदर जितज रत प्रिं उमासुतं प्रियवरदं सुशङ्करं नमाम्यघं विबुधवरं गणेश्वरं वनेचरं वरनगजासुतं वसुरं कवीश्वरं नुतविनुतं यशस्करं मनोहरं मणिमकुटैकभूषणं नमाम्यघं विबुधवरं गणेश्वरं तमोघरं पितृसदृशं गणाधिपम् मृतौ गतं श्रुतिरसमेककामदम् अरोपमं पुलदं दयाकरं नमां यघं विबुधवरं गणेश्वरं जगत्पतिं प्रणवभवं प्रभाकरं जटाधरं जय क्रतुप्रियं नमां यघं विबुधवरं गणेश्वरं धुरन्धरं दिविजतनुं जनाधिपम् गजाननं मुदित हृदं मुदाकरं शोचे स्मितं वरदकरं विनायकं न मां जगं गणेश्वरम् इति गणेश्वरस्तुति सम्पूर्णम् ॐ गं गणपतये नमः ॐ गणपतये नमः गणपति अपराधक्षमापणस्तोत्रम् ओ कृता नैव पूजा मया भक्त्यभावात् प्रभो मन्दिरं नैव वा दृष्टं तवैकं क्षमाशीलकारुण्यपूर्णप्रसीद समस्तापराधं क्षमस्वैकदन्त न पाद्यम प्रदत्त न चाध्यम प्रदत्त न वापुष्पेक नजेशान शंभों तनूज प्रसीद समस्तापराधम समस्वैकद नाम मोदक लड्डुकं पाय संवा नुद्धोदक जा पराशिक्तिपुत्रप्रसीद समस्तापराधं क्षमस्वैकदन्त न यागकृतो नोपवासश्चतुर्थ्यां न वा तर्पणार्धं जलं चार्पितन्ते विभोषा सत श्रेष्ठदेव प्रसीद समस्तापराधं प्रसीद प्रसीद प्रभो विघ्नराज प्रसीद प्रसीद प्रभो लोकनाथ प्रसीद प्रसीद प्रभो देव मुख्य समस्तापराधम इति गणपति अपराध क्षमापण स्तोत्रम संपूर्ण लोका समस्ता सुखिनोत लोका समस्ता सुखिनोत लोका समस्ता सुखिनोत ओम शांति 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 स्वस्ते Thank you